शिरसा देवं गौरी पुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुत्कामात सिद्धये प्रथमं वक्रतुंडं च एकदंतं द्वितीयकं तृतीयं कृष्णपिंगाक्षं गजवक्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचंद्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसंज्ञं जपठेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं प्रभुः।